प्रधानमंत्री नरेंद्र मोदी अद्य असमस्य राजधान्यां गुवाहाटीनगर्यां कुर्यात् 11,000,000,000-रूप्यकसम्मितानां विकासपरियोजनानां शुभारम्भम्। मातृकामाख्या दिव्यपरियोजनायाः अपि आधारशिलां स्थापयेत् तत्र प्रधानमन्त्री। भाजपा इत्येतस्य दलस्य वरिष्ठः नेता अथ प्राक्तनः उपप्रधानमन्त्री लालकृष्ण अडवाणी देशस्य सर्वोच्चसम्मानेन भारतरत्नेन बहुमानयिष्यते। प्रधानमन्त्रिणा स्वयं एक्स इत्यत्र लिखितं यत् अहम् एतद् विज्ञापनक्रमे अतीव प्रसन्नः यत् आडवाणीवर्यः भारतरत्नेन सम्मानयिष्यते इति। भाजपा इत्येतस्य ग्रामं गृहं च प्रति चलता इत्यस्य नवाभियानस्य समारम्भः स्यात् अद्य प्रभृति। अभियानस्य एतस्य उद्देश्यं तावत् केन्द्रप्रशासनस्य राज्यप्रशासनानां च जनकल्याणकारिणीनां योजनानां पङ्क्त्यां सर्वान्तिमस्थाने उपविष्टं जनं यावत् प्रापणमात्रम्। चिली देशे दावानलेन जातः भयङ्करः विनाशः। तत्रत्येन राष्ट्रपतिना सम्पुष्टं यत् 40 जनाः तत्र मृत्युं गताः। अथ क्रीडावार्तासु इंग्लैंड दलविरुद्धं विशाखापत्तनम क्रिकेट निकषस्पर्धायाः तृतीयदिने स्वस्थितिम् इतोपि दृढयितुम् अवतरेत् क्रीडाङ्गणे भारतम्। द्वितीयदिनान्तं यावत् भारतस्य समग्रमग्रत्वं तावत् 170 धावनाङ्कानाम्। अभिवादे, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमन्त्री नरेंद्र मोदी गुवाहाट्याम् 11,000,000,000-कोटिमितराशेः परियोजनानाम् उद्घाटनम् आधारशिलां च अद्य स्थापयेत्। तीर्थस्थलानां यात्रिणां कृते विश्वस्तरीयसुविधाकल्पनं प्रधानमन्त्रिणः मुख्यम् अवधानक्षेत्रम् अस्ति। एतस्मिन् प्रयासे महत्त्वपूर्णविषयेषु प्रधानमन्त्री अनेकासां प्रमुखपरियोजनानाम् आधारशिलां स्थापयेत्। एतासु परियोजनासु मातृकामाख्या दिव्यपरियोजना सम्मिलिता अस्ति। एषा परियोजना कामाख्या मन्दिरे तीर्थयात्रिभ्यः विश्वस्तरीयसुविधाः कल्पयिष्यति। प्रधानमन्त्री 34,000,000,000-अधिकराशेः अनेकासां मार्गोन्नयनपरियोजनानाम् अपि आधारशिलां स्थापयेत् तत्र। एतस्यां परियोजनायाम् 38 सेतून् समेत्य 43 मार्गाः सम्मिलिताः सन्ति। प्रधानमन्त्री राज्ये खेलाधारभूतसंरचनां दृढां कर्तुमपि परियोजनानाम् आधारशिलां तत्र स्थापयेत्। भारतीय जनता पार्टी दलं लोकसभा निर्वाचनम् आलक्ष्य अद्य आरभ्य राष्ट्रव्यापी गाँव चलो घर चलो इत्येतदभियानं प्रारप्स्यति। एतद् अभियानं फेब्रुवरी मासस्य 11 दिनाङ्कं यावत् प्रचलितं भविष्यति। एतस्मिन् अवधौ 7 ग्रामाणां नगराणां च प्रत्येकस्मिन् मतदानकेन्द्रे दलस्य कार्यकर्ता उपस्थितः भविष्यति। एतदभियानान्तर्गतं दलस्य नेतारः मोदीप्रशासनस्य उपलब्धीः योजनाः च प्रतिजनं सूचयिष्यन्ति। अत्र प्रायः 60 लाख कार्यकर्तारः भागं गृह्णीयुः। प्रधानमन्त्री नरेंद्र मोदी ह्यः ओडिसा राज्यस्य सम्बलपुर जनपदे विशालजनसभाम् एकां सम्बोधितवान्। प्राक्तनस्य उपप्रधानमन्त्रिणः लालकृष्ण अडवाणी इत्यस्य योगदानं प्रशंस्य प्रधानमन्त्रिणा स्वभाषणारम्भः कृतः। तेन इह जनसभायाम् उक्तं यत् सम्माननम् एतद् वस्तुतः तस्य विचारविशेषस्य अस्ति येन राष्ट्रम् अहर्निशं प्रथमक्रमे स्थाप्यते इति। प्रधानमन्त्री उक्तवान् यत् आडवाणीवर्यः भारतस्य लोकतन्त्रम् एकस्य दलस्य एकस्य परिवारस्य च कारागारात् मोक्तुं निरन्तरं सङ्घर्षमग्नः दरीदृष्टः। आडवाणीवर्येण पारिवारिकविचाराधिपत्यविरुद्धम् आह्वानपुरस्सरं भारतस्य लोकतन्त्रं सर्वसमावेशात्मकं राष्ट्रवादभावभृतं विचारक्रमं प्रति संयोजितवान् इति प्रधानमन्त्रिणः वक्तव्यम्। इतः पश्चात् निर्वाचनात् प्राग्वर्तिनम् अध्यावधिकम् अर्थसङ्कल्पपत्रम् आलक्ष्य अपि असौ प्रतिपादितवान् यत् सङ्कल्पपत्रम् अर्थपरम् ऐषमः निर्धनानां शक्तीकरणस्य सम्पूर्णतः समाश्वासनम् इति। प्रधानमन्त्रिणा केन्द्रप्रशासनस्य सौरोर्जा सम्बद्धः उपक्रमः नूनं निर्धनेभ्यः विद्युन्मूल्यं शून्यायितं कुर्यात् इत्यपि सविश्वासं वर्णितवान्।
हम एलईडी बल्ब की नई क्रांति देश में लाए ताकि बिजली का बिल कम हो। अब हमारा प्रयास है कि देश के गरीब का बिजली बिल भी 0 हो जाए। इसलिए इस बजट में 1 करोड़ परिवारों के लिए रूफटॉप सोलर पावर स्कीम की घोषणा की गई है। इससे छत पर सोलर पैनल लगाकर बिजली पैदा करने वालों को मुफ्त बिजली तो मिलेगी ही, वो ज्यादा बिजली पैदा कर उसे बेचकर उसके भी पैसे की कमाई कर सकेंगे। प्रधानमंत्री नरेंद्र मोदी पाली इत्यत्र आयोजितं सांसदखेलमहाकुम्भं दृश्यश्रव्यतन्त्रसाहाय्येन सम्बोधितवान्। स्वीयसम्बोधनक्रमे सः निरूपितवान् यत् सांसदखेलमहाकुम्भरूपे क्रीडासमायोजनविशेषे क्रीडकेषु उत्साहः आत्मविश्वासः च दृश्यते। तावदद्यत्वे प्रशासनमपि क्रीडां प्रति क्रीडकान् इव एव समम् अनुरागं धत्ते इति। सांसद खेल महाकुंभ, उसमें जो उत्साह दिख रहा है, ये जो आत्मविश्वास नजर आ रहा है, आज हर खिलाड़ी की, हर युवा की पहचान ये उत्साह, ये उमंग, ये जोश बन चुका है। आज खेलों के लिए सरकार की भी वही स्पिरिट है जो मैदान पर खिलाड़ी की होती है। तेन उक्तं यत् भाजपादलसम्बद्धः सांसदखेलमहाकुम्भः जनपदेषु राज्येषु च लक्षशः क्रीडकान् क्रीडनाय समुचितम् अवसरं ददाति इति। क्रीडामहाकुम्भः एषः नूतनानां क्रीडकानाम् अन्वेषणाय, तेषु क्रीडागतायै पारङ्गततायै, सम्बद्धाभिप्रवृद्धि प्रवर्धनाय च नूतनं माध्यमस्वरूपं जायते। प्रधानमन्त्री सन्दिष्टवान् यत् अवश्यं क्रीडामात्रं बह्वीभ्यः दुष्प्रवृत्तिभ्यः युवजनान् रक्षति। खेलों की एक बहुत बड़ी ताकत ये भी होती है कि खेल युवाओं को बहुत सी बुराइयों से बचाकर रखते हैं। खेलों में इच्छा शक्ति मजबूत होती है, एकाग्रता बढ़ती है, हमारा फोकस क्लियर रहता है। चाहे ड्रग्स का जाल हो, दूसरे पदार्थों की लत हो, जो खिलाड़ी हैं वो इन सब से दूर रहता है। इसलिए खेल व्यक्तित्व के विकास में भी बड़ी भूमिका निभाते हैं। भाजपा इत्येतस्य दलस्य वरिष्ठः नेता अथ प्राक्तनः उपप्रधानमन्त्री लालकृष्ण अडवाणी देशस्य सर्वोच्चसम्मानेन भारतरत्नेन बहुमानयिष्यते। अडवाणीवर्याय भारतरत्नप्रदानस्य सूचनां स्वयं प्रधानमन्त्री नरेंद्र मोदी एक्स इत्याख्ये सामाजिकान्तर्जालफलके प्रख्यापितवान्। प्रधानमन्त्रिणा तत्र लिखितं यत् अहम् एतद् विज्ञापनक्रमे अतीव प्रसन्नः यत् लालकृष्ण अडवाणीवर्यः भारतरत्नेन सम्मानयिष्यते इति। अहमपि तम् उक्तवान् वस्तुतः एतेन सम्मानेन बहुमानितः स्यादसौ इति अभिनन्दितवान् अपि। सः स्मदीयकालखण्डस्य सर्वाधिकसम्मानितराजनेतृषु अन्यतमः अस्ति। भारतस्य विकासाय तदीयं योगदानम् अविस्मरणीयमस्ति। तस्य जीवनं तृणमूलस्तरीयात् कार्यात् समारभ्य भारतस्य उपप्रधानमन्त्रीरूपेण देशस्य सेवां यावत् गतम्। सः अस्माकं गृहमन्त्री, सूचनाप्रसारणमन्त्री च जातः, यत्र तेन स्वचिह्नं विशिष्टं स्थापितं। तस्य संसदीयम् आचरणमपि सदैव अनुकरणीयं, समृद्धान्तरदृष्टिपूर्णं च आसीत् इति। फरीदाबादनगरे हरियाणा प्रशासनस्य अतुलनीयानि नवसंख्याकानि वर्षाणि इति शीर्षकसमन्वितस्य पुस्तकस्य विमोचनसमये देशस्य उपराष्ट्रपतिः जगदीप धनखडः अवदत् यत् एतत् राज्यं नीतिषु सुस्पष्टतायाः आधारेण देशे प्रथमस्थाने शोभते। राज्यस्य मुख्यमन्त्रिणः मनोहरलाल खट्टरस्य प्रशंसायाम् असौ अवदत् यत् राज्ये यानि अपि परिवर्तनानि जातानि तानि न तथा सहजानि आसन्। उपराष्ट्रपतिः तावत् निर्धनान् आलक्ष्य केन्द्रप्रशासनपक्षतः समर्पितानां योजनानां अपि विशेषतः प्रशंसां कृतवान्। इन्होंने जो हरियाणा में किया काम आसान नहीं था, बहुत मुश्किल था। और सबसे बड़ी जो उपलब्धि है कि हरियाणा प्रांत आज के दिन देश में रोल मॉडल है
transparent, accountable, honest recruitment process. केन्द्रीय मंत्री अनुराग सिंह ठाकुरः उक्तवान् यत् प्रेम्णः आपणके द्वेषस्य वस्तूनि विक्रीयमाणानि अत एव सङ्घटनविशेषः विपक्षिदलानां साम्प्रतिकः विकीर्णः इव प्रतिभाति इति। अत एव प्रथमं नीतीशकुमारः अधुना ममता बनर्जी इत्यसौ अपि सङ्घटनविशेषं बहुदलगतम् अत्यजत् इति। अधुना तावत् ममता बनर्जी इत्येषा अपि वदति यत् कांग्रेस् इत्येतद्दलं निर्वाचनपरिणामे 40 आसनानि जेतुं न शक्ष्यति इति। मोहब्बत की दुकान में नफरत का सामान बिक रहा है, तभी तो पहले नीतीश कुमार जी चले गए, अब ममता बनर्जी जी जाने का नाम ले रही हैं और ये भी कह रही हैं कि कांग्रेस को 40 सीटें भी नहीं मिलेंगी और बंगाल में तो कांग्रेस का खाता भी नहीं खुल पाएगा। समान नागरिक संहितार्थं वैधानिके संघर्षे संलग्नः अधिवक्ता अश्विनी उपाध्यायः वक्ति यत् उत्तराखण्डे समान नागरिक संहितायाः कार्यान्वयनेन वर्षदशकतः अपि अधिकसमयतः प्रचलिताः कुरीतयः कुप्रथाः वा समापिताः भवेयुः। सर्वेभ्यः ननु समानाधिकाराः प्राप्स्यन्ते। अथ पुत्रस्य पुत्र्याः पुरुषस्य महिलायाः च मध्ये उत्पाद्यमानः समाजगतभेदविषयः उन्मूलितः भविष्यति। विशाखापत्तनम इत्यत्र भारते इंग्लैंड दलयोः मध्ये क्रिकेट क्रीडायाः द्वितीय निकषस्पर्धायाः ह्यः द्वितीये दिनान्ते भारतेन विना क्षतिम् 28 धावनाङ्काः अर्जिताः। इतः पूर्वं ह्यः एव इंग्लैंड दलं 53,200 धावनाङ्कान् एव अर्जितुं समर्थम् अभवत्। इंग्लैंड दलार्थं जैक क्राउली इत्येतेन सर्वाधिकाः 76 धावनाङ्काः निर्मिताः। तं विहाय इंग्लैंड दलस्य न कश्चन अपि अन्यः वेल्लकः आपेक्षिकं विशिष्टं प्रदर्शनं कर्तुं शक्तः अभवत्। जसप्रीत बुमराह इत्यसौ तीव्रकन्दुकक्षेपकः भारतार्थं 6 क्रीडकान् क्रीडातः बहिष्कृतवान्। इतः पूर्वं तु ह्यः एव भारतेन स्वकीये प्रथमक्रमे 96,300 धावनाङ्काः उपार्जिताः आसन्, यत्र यशस्वी जायसवाल इत्यसौ विशिष्टान् 9,200 धावनाङ्कान् समर्जितवान्। प्रियवीक्षकाः, वार्तावली कार्यक्रमस्य अभिनवाङ्कस्य पुनः प्रसारणम् अद्य प्रातः 7:30 भवेत् इति अवधारयन्तु।